श्रीमद्भागवत विरचितम् अष्टाङ्गहृदयं स्तोत्रस्थानं रोगानुत्पादनीयम् अध्यायम्। श्लोकः। कासस्य रोधात् तद्रुधिः श्वासा अरुचिहृद्यामयः शोषो हिद्मा च कार्योऽत्र कासाः सुतरां हृदिः। समासः। श्वासश्च अरुचि च हृद आमयः। अरुचिः नारुचिः हृदः आमयः हृदामयः तस्य वृद्धिः तद्वृद्धिः। संधि। रोगात् प्लस तत् संयोग संधि। शोषः प्लस हित्मा विसर्ग संधि। कार्यः प्लस अत्र विसर्ग संधि। सुतरां प्लस विधिः अनुस्वर संधि। संधि इंसर्ट समास। तत् प्लस वृद्धि संयोग संधि। हृद प्लस आमयः संयोग संधि। श्वास प्लस आरुचिः सवर्ण दीर्घ संधि। अंतर्लिंग विभक्ति वचनानि। रोगात् अकारांत पुल्लिंग पंचमी विभक्ति एकवचनं रोधः शब्दः। तत् नपुंसक प्रथमा विभक्ति एकवचनं तत् शब्दः। शोषः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनं शोषः शब्दः। कार्यः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनं कार्यः शब्दः। हिद्मा अकारांत स्त्रीलिंग प्रथमा विभक्ति एकवचनं। सुतरां नपुंसक प्रथमा विभक्ति सुतरां शब्दः। विधिः इकारांत पुल्लिंग प्रथमा विभक्ति एकवचनं। वृद्धिः इकारांत पुल्लिंग प्रथमा विभक्ति एकवचनं। हृद दकारांत पुल्लिंग प्रथमा विभक्ति एकवचनं। आमयः अकारांत पुल्लिंग प्रथमा विभक्ति बहुवचनं। श्वास अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनं। पदार्थ। कासस्य of cough. रोधात् from suppression. तद्वृद्धिः it increases. श्वास asthma. अरुचि anorexia. हृद आमयः epigastrium distress. शोषः emaciating illness. हिद्मा hiccups. च and कार्य treatment. अत्र here. कासः cough. अन्वय। कासस्य रोधात् तद्रुधिः श्वास अरुचि हृदामयः शोषो हिद्मा च अत्र कासः विधिः सुतरां कार्यः। अर्थ। A suppression of a kasa cough results in its aggravation. Besides precipitating shwasa asthma, aruchi anorexia hridroga, epigastrium distress, shosa, emaciating illness, and hidma hiccup. In these conditions, the management recommended for kasa cough is definitely to be adopted. धन्यवाद।